ओम नमो भगवते वासुदेवाय। अथ श्री विष्णु सहस्रनाम स्तोत्रम। यस्य स्मरण मात्रेण जन्म संसार बंधनात् विमुच्यते नमस्तस्मै विष्णवे प्रभु विष्णवे। नमः समस्त भूतानामादि भूताय भूभृते अनेक रूप रूपाय विष्णवे प्रभु विष्णवे। वैशंपायन उवाच। श्रुत्वा धर्मानुशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच। किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवः शुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसार बन्धनात्। भीष्मवाच। जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सत्तोत्थितः तमेव चार्चेत् नित्यं भक्त्या पुरुषं व्ययं ध्यायन्स्तुवन्नंश्च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातिगो भवेत्। ब्रह्माण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तुवैरः चैन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणम्। पवित्राणां पवित्रं यो मंगलानां च मंगलम दैवतं देवतानां च भूतानां यो व्यः पिता। यतः सर्वाणि भूतानि भवन्त्यादि योगाग्मे यस्मिन् प्रलयं यान्ति पुनरेव योगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णुर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौडानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ओम विश्वं विष्णुर्वषट्कारो भूत भव्य भवत् प्रभु भूतकृत भूत भृत भावो भूतात्मा भूत भावनः भूतात्मा परमात्मा च मुक्तानां परमागति अव्ययः पुरुषः साक्षी क्षेत्रज्ञोक्षरेव च। योगो योगविदां नेता प्रधान पुरुषेश्वरः नारसिंह वपुः श्रीमान केशवः पुरुषोत्तमः सर्वः शर्वः शिवः स्थाणुर्भूतादिर्निधिर्व्यः संभवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभू शंभुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मत्प्रभु विश्वकर्मा मनुस्तष्टा स्तविष्टः स्थविरो ध्रुवः अग्रहा शाश्वतः कृष्णो लोहिताक्षः प्रदर्दनः प्रभूतस्त्रिकगुब्धां पवित्रं मंगलम परम। ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमाक्रमः अनुत्तमो दुरादर्शः कृतज्ञः कृतरात्मवान् सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः अहः संवत्सरो व्यालः प्रत्यः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिर्च्युतः वृषाकपिर्मेयात्मा सर्वयोर्विनिष्ठितः वसुर्वसुमनः सत्यः समात्मा संमितः समः अमोघ पुंडरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशरा बभ्रुर्विश्वयोनि शुचिर्शवः अमृतः शाश्वतः स्थाणुर्वरारोहो महातपः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविद्व्यङ्गो वेदांगो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहंश्च चतुर्दंश्च चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुर्मोघः शुचिरुर्जितः अतीन्द्रः संग्रहः सर्गो धृतात्मा न्यमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधु अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महादुतिः अनिर्देश्य वपु श्रीमान मे आत्मा महाधृधिक् महेश्वासो महिर्भर्ता श्रीनिवासः सदां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविन्दां पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक् सिंहः संधाता संधिमांस्त्रः अजो दुर्मर्षणः शास्ता विश्वतात्मा सुरारिः गुरुर्गुरुत्मो धाम सत्यः सत्यपराक्रमः निमिषो निमिषः स्रग्वी वाचस्पतिरुदारधि अग्रणी ग्रामणी श्रीमान्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपाद आवर्तनो निवृतात्मा संवृतः संप्रमर्दनः अहत् संवर्तको वह
हरिनिरनिलो धरणीधरः सुप्रसादः सुप्रसन्नात्मा विश्वदृग् विश्वभोग विभु सत्कृतः साधुर्जहर्नुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचि सिद्धार्थः सिद्धसंकल्पः सिद्धिदः सिद्धिसाधनः वृषाही वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः शुद्धिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः ओजस्तेजो धुतिधरः प्रकाशात्मा प्रतापनः वृद्धः स्पष्टाक्षरो चंद्रांशुर्भास्करधुतिः अमृतांशुद्भवो भानु शशबिंदु सुरेश्वरः औषधम जगतः सेतु सत्यधर्मपराक्रमः भूत भव्य भवन्नाथः पावनः पावनो नलः कामः कामकृतकान्तः कामः कामप्रदः प्रभु युगादिकृद्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तिरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रतितः प्राणः प्राणदो वासुवानुजः अपां निधिर्तिष्ठानं प्रमत्तः प्रतिष्ठितः स्कंदः स्कंदधरो धुर्यो वर्दो वायुवाहनः वासुदेवो बृहद्भानुर्राजदेवः पुरंदरः अशोकस्तारणस्तारः शूरः शौर्यजनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभोर्विन्दाक्षः पद्मगर्भः शरीभृत् महर्दिरिद्धो वृद्धात्मा महाक्षो गरुणध्वजः अतुलः शर्भो भीमः सम्यज्ञो हविर्हरि सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सह महीधरो महाभागो वेगवान् मिताशनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुह व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः परधे परम स्पष्ट स्तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविद्युत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथु हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरुद्धक्षजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रह उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णः स्तविष्टो भूर्धर्मयुपो महामखः नक्षत्रनेमिर्नक्षत्री चमा चामः समीहनः यज्ञेज्यो महेजश्च क्रतुः सत्रं सदां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं सुवृतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जित्क्रोधो वीरबाहुर्विदारणः स्वापनः सवोषी व्यापी नैकात्मा नैककर्मकृत वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुप्त धर्मकृतधर्मी सत्सतक्षमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गवस्तिनेमिः सत्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः पुत्रो गोप्तिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमभो मृतपः सोमः पुरुजित्पुरुषोत्तमः विनयोज्जयः सत्यसन्धो दाशार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुंदो मित विक्रमः अम्भोनिधिर्तात्मा महोदधिशयोऽन्तकः अजो महार स्वाभाव्यो जितामित्रः प्रमोदनः आनंदो नंदनो नंदः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्री दशाध्यक्षो महाशंगः कृतान्तकृत महावराहो गोविंदः सुषेणः कनकांगदी गुहो गभीरो गहनो गुप्तचक्र यदाधरः वेदाः स्वांगोजितः कृष्णो द्रोणः संकर्षणोच्युतः वर्णो वार्णो वृक्षः पुष्कराक्षो महामनः भगवान् भगवानंदी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गते सत्तमः सुधन्वा खंड परशुर्दारुणो द्रवणप्रदः दिवेस्प्रक् सर्वदृग्व्यासो वाचस्पतिर्योनिजः सामगः साम निर्वाणं भेषजं विशक संन्यासकृच्छं शांतो निष्ठा शांति परायणं शुभांगः शांतिदः सृष्टा कुमुदः कुवलेशया गोहिता गोप्तिर्गोप्ता वृषभाक्षो वृषप्रियः अनिर्वर्ती निवृतात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षाः श्रीवासः श्रीपतिः श्रीमतांबरः
श्रीधः श्रीसुः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमाल्लोत्रयाश्रयः स्वच्छः स्वङ्गः सदानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्ह संचयः उदीर्णः सर्वतश्चक्षुरनीशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिष्मानर्चितः कुम्भो विश्वदात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मित्रविक्रमः कालनेमी निहावीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिया हरिः कामदेवः कामपालः कामीकान्तः कृतागमः अनिर्देश्य वपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्माण्यो ब्रह्मा ब्रह्मा ब्रह्म विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्माज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतु महायज्ञो महाहवि स्वः स्वप्रियः स्तोत्रं स्तुतिः स्तोता गणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरयिता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुम्नः हवि सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्यपरायणः शूरसेनो यदुश्रेष्ठः सन्निवासः स्वयामुनः भूतावासो वासुदेवः सर्वासु निलयोन्नलः दर्पः दर्पदो दृप्तो दुर्धरोधा पुराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिर्व्यक्तः शतमूर्तिः शताननः एको नैकः सवः कः किं यत्तत्पद् मनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः स्वर्णवर्णो हेमांगो वरांगश्चन्दनांगदी वीरः विष्मः शून्यो वृताशीर्चलश्चलः अमानीमान दो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्यः सत्यमेधा धराधरः तेजो वृषो दुधीधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशंगो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्वेद विदेकपाद समावर्तो निवृतात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा शुभांगो लोक सारंगः सुतंतुस्तंतु वर्धना इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुंदरः सुंदो रत्ननाभः सुलोचनः अर्को वाजसनः शंगी जयन्तः सर्वविजयी स्वर्णबिंदुर्क्षोभ्यः सर्ववागी सुरेश्वरः महाहृदो महागर्तो महाभूतो महानिधि कुमुदः कुंदरः कुंदः पर्जन्यः पावनोन्निलः अमृताशो मृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रोत्तापनः न्यग्रोधो दुम्बरो श्चाणुरान्ध्रनिषूदनः सहस्रार्ची सप्तजीवः सप्तैधः सप्तवाहनः अमूर्तिरनघो चिन्त्यो भयकृद भयनाशनः अणोबृहत्कृशः स्थूलो गुणभृन्निर्गुणो महान् अधृतः स्वधृतः स्वास्य प्राग्वंशो वंशवर्धनः भारभृत् कथितो योगी योगीशः सर्वकामदः आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डोदमितान्तमः अपराजितः सर्वसहो न्यन्तान्यमोयमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियाघोरः प्रियकृतप्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरुचिर्हुत भोगविभुः रविविलोचनः सूर्यः सविता रविलोचनः अनन्तो हुत भोगभोक्ता सुखदो नैकजोग्रजः अनिर्विण्णः सदामर्षिः लोकाधिष्ठानं मद्भुतः सनातनतमः कपिलः कपिरप्यः स्वस्तिदः स्वस्ति कृत स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरौद्रः कुंडली चक्री विक्रमयोर्जित शासनः शब्दातिगः शब्दसः शिश्रः शर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः क्षमणाम्बरः विद्युत्तमो वीतभयः पुण्यश्रवण कीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः संतो जीवनः परिवस्थितः अनन्तरूपो अनन्तश्रीर्जित मन्युर्व्यापः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशि
अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जन्मान्दिर्भीमो भीमपराक्रमः आधारनीलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजरातकः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृतज्ञ कृतज्ञ यज्ञभुज्ञ साधना यज्ञान्तकृतज्ञ गुहान् मन्नाद एव च आत्मयोनिः स्वयं जातो वैखानः सामगायनः देवकीनन्दनः सृष्टा चतिशः पापनाशनः शङ्खप्रनन्दकी चक्री शाङ्खधन्वा गदाधरः रथाङ्गपाणिर्क्षोभ्यः सर्वप्रहरणायुधः। ॐ नमो भगवते वासुदेवाय। इतिदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्र दिव्यानामशेषेण प्रकीर्तितम्। यः इदं शृणुयान्नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किंचित् सो मुत्रेह च मानवः। वेदांतको ब्राह्मण स्यात् क्षत्रियो विजयी भवेत् वैश्यो धन समृद्धः स्यात् शूद्रः सुखं वाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मार्थार्थी चार्थमाप्नुयात् कामान वाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजाम्। भक्तिमान्यः सदुत्थाय शुचिस्तुर्गत मानसः सहस्रं वासुदेवस्य नाम्नामेत प्रकीर्तयेत् यशः प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमं न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगो धृतिमान् बलरूप गुणान्वितः। रोगार्थो मुच्यते रोगाद् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः दुर्गान्यति ऋत्याशु पुरुषः पुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्ति समन्वितः। वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपाप विशुद्धात्मा याति ब्रह्म सनातनम्। न वासुदेव भक्तानां शुभं विद्यते क्वचित् जन्म मृत्यु जरा व्याधि भयं नैवोपजायते। इमं स्वं धियानः श्रद्धा भक्ति समन्वितः युज्येतात्म सुखं सुख शांति श्रीधृति स्मृति कीर्तिभिः न क्रोधो न च मात्स्यं न लोभो न शुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे। धौ सच्चन्द्रार्क नक्षत्राखं दिशो भूर्मुहोदधि वासुदेवस्य वीरेण विधृतानि महात्मनः ससुरासुरगन्धर्वं सचोरसुगराक्षसं जगदशे वर्ततेदं कृष्णस्य सचराचरम्। इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं धृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च। सर्वागमनामाचारः प्रथमं परिकल्पते आचार प्रभुवो धर्मो धर्मस्य प्रभुरुच्युतः। ऋषयः पितरो देवा महाभूतानि धातवः जंगमा जंगमं चेदं जगन्नारायणोद्भवम्। योगो ज्ञानं तथा सांख्यं विद्या शिल्पादि कर्म च वेदाः शास्त्राणि विज्ञानमेत तत्सर्वं जनार्दनात्। एको विष्णुर्महद्भूतं पृथग् भूतान्यनेकशः त्रिलोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभोगवयः। इमं स्वं भगवतो विष्णुर्व्यासेन कीर्तितं पठेत् चेत् पुरुषः श्रेयः प्राप्तुं सुखानि च। विश्वेश्वरमुजं देवं जगतः प्रभुवाप्ययं भजन्ति ये पुष्कराक्षं नाते यान्ति पराभवम्। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय।